फलेच्छय विचित्रालंकारः विचित्रं तत्प्रयत्नश्चेत् विपरीतः फलेच्छय नमन्ति सन्तस्त्रैलोक्यादपि लब्धुं समुन्नतिम् समीचीनम् विचित्रं तत्प्रयत्नश्चेत् विपरीतः फलेच्छय फलेच्छया अर्थात् किंचित् फलं मम आवश्यकम् इति भावेन तत्र इच्छा वर्तते यत्फलम् अस्माभिः अपेक्षते तदनुसारेण अस्माभिः प्रयत्नः करणीयः लोके तथा वर्तते परन्तु विपरीतप्रयत्नः यदि क्रियते तदानीमपि अस्माभिः यत् फलम् अपेक्षितं तत् यदि उपलभ्यते तर्हि विचित्रालंकारः इति उच्यते फलेच्छया कस्यचित् फलस्य प्राप्ति अभिलाषेण विपरीतः प्रयत्नः यदि क्रियते तत् विचित्रालंकारः समुन्नतिं लब्धुं किं करणीयम् इदानीं हिमालयस्य पर्वतस्य उपरि गन्तव्यं चेत् अस्माभिः किं करणीयम् उपरि गमनं करणीयम् एवमेव सज्जनाः किं कुर्वन्ति इति उच्यते सज्जनाः उन्नतस्थानं प्राप्तुं किं कुर्वन्ति नमन्ति नमनं नाम स्वशरीरं एवं नमस्कारादिकं कुर्वन्ति एवञ्च उन्नतस्थानं गन्तुम् उपरि न गच्छन्ति नमन्ति नमनं कुर्वन्ति पृथ्वीभावं प्रदर्शयन्ति अतः विरुद्धप्रयत्नः कृतः परन्तु ये अत्यन्तं विनीताः भवन्ति ते समाजे उन्नतस्थानं गच्छन्ति एवञ्च उन्नतस्थानं गन्तुम् उपरि गन्तव्यं किल उपरि न गम्यते विना विनम्रता एवञ्च पृथ्वीभावः एवं क्रियते परन्तु उन्नतिं प्राप्नुवन्ति इति उन्नतिरूपफलेच्छया अत्र नमनं क्रियते इति कथनात् विपरीतफलेच्छया विपरीतप्रयत्नः कृतः फलेच्छया विपरीतप्रयत्नः कृतः अतः विचित्रालंकारः समीचीनम् with a desire to obtain a particular result where an opposite endeavor is made the figure is vichitram wise men bow down in order to reach height for above the three worlds if they want to get the place of above three worlds they are bow down the wise men bow down in order to reach a height for above the three worlds this is the example so फलेच्छया तदनुगुण प्रयत्नः न कृतः विपरीत प्रयत्नः कृतः अथापि तत्र फलम् उपलब्धम् अतः अत्र विचित्रालंकारः here the wise men do the opposite that means bending of what they wish to attain height and hence it is vichitralankara they wish to become height they wish to go to become height but they are bending themselves so vichitra prayatna kritah the opposite endeavor is made so it is vichitra alankara vichitrasya aparam udaharanam malinayitum khalavadanam vimalayanti jaganti deva kirtiste mitrahladam kartum mitraya drishyati pratapopi samichinam atra malinayitum नाम मलिनं कर्तुं यत्किंचित् मलिनं कर्तुं किं करणीयं मलिनं तत्र प्रक्षेपणीयं मलिनं कर्तुं परन्तु तदा न क्रियते मलिनं कर्तुं विमलं क्रियते विरुद्ध प्रयत्नः अत्र क्रियते तदेव उच्यते
मलिनयितुं विमलयति तदेव उच्यते मलिनयितुं खलवदनं विमलयन्ति जगन्ति देव कीर्तिस्ते हे देवा ते कीर्तिः जगन्ति विमलयन्ति ज्ञातं वा हे देवा ते कीर्तिः जगन्ति विमलयन्ति इत्यस्य अर्थः कः जगन्ति इत्यस्य किं जगत् जगति जगन्ति इति शब्दः अत्र बहुवचनं अनेकत्वं जगत् जगति जगतः जगन्ति इति धातुः नास्ति जगत् जगति जगन्ति जगन्ति इत्यस्य अर्थः कः बहूनि विश्वानि इत्यर्थः अनेकानि विश्वानि ते कीर्तिः विमलयन्ति अर्थात् सर्वत्र प्रसुतं वर्तते तव कीर्तिः तेन तव कीर्तिः सर्वत्रापि शुद्धिं करोति अतः खलवदनं मलिनयितुं ये आचार्य दुष्टाः वर्तन्ते आचार्य कुतः विमलयन्ति बहुवचने न ते कीर्तिः हे देवा जगन्ति विमलयन्ति जगन्ति इति बहुवचनं जगत् जगति जगन्ति इति शब्दः नपुंसकलिंग शब्दः ज्ञातं वा आम् अतः कीर्तिः ते जगन्ति नैव न ज्ञातम् कीर्तिः कर्ता विमलयन्ति कार्यपदम् किन्तु न ज्ञातम् आचार्य इदानीम् अत्र विमलयन्ति इति वर्तते विमलयन्ति इति धातुः विमलयति विमलयतः विमलयन्ति जगन्ति विमलयन्ति अनेकानि विश्वानि विमलयन्ति विमलयन्ति इत्यस्य अर्थः कः शुद्धीकुर्वन्ति इत्यर्थः प्यूरिफैंग दी many countries many जगन्ति विमलयन्ति जगन्ति कर्तृपदः ते कीर्तिः तव कीर्तिः तव अयं प्रश्नः एवं किल ते कीर्तिः तव कीर्तिः हे देवा जगन्ति विमलयति इति भवेत् इति वा आम् आम् अहमेतत् मन्ये कर्ता कर्तृपदं कीर्तिः तव कीर्तिः सम्यक् विमलयति वस्तु विमलयति अथवा किमपि तत् तव कीर्तिः तत् विमलयति कर्तृपदं पुनः एकवचने वर्तते इति एवं किल प्रायः मम अयम् अभिप्रायः प्रायः तत्र विमलयति इति भवेत् print mistake यस् ज्ञातं वा आमाम् इदानीं ज्ञातम् तदेव तदेव तत्र अन्यथा लिखितं तत् तावदेव
प्रिंट मिस्टेक जगन्ति इति वर्तते अतः अत्रापि विमलयन्ति इति अभूत् यतः तव पुस्तकं पश्यतु तत्रैव अधोभागे किं लिखितमिति अत्र मलिनयितुं विमलयति इति वर्तते आम् आम् पश्यामि अतः इदानीं गच्छन्ती अस्ति वा कुत्रापि स्थापितं वा वाहनं स्थापितम् अतः हेम् अनन्तरं मित्र आह्लादं कर्तुं मित्राय दृश्यति इति वर्तते मित्र आह्लादं कर्तुं मित्रं नाम अत्र फ्रेंड इत्यर्थः मित्रम् इति नपुंसकलिङ्गशब्दस्य फ्रेंड इत्यर्थः मित्राय इत्यत्र सूर्याय इत्यर्थः मित्रः इति पुल्लिङ्गशब्दस्य अर्थः सूर्यः इत्यर्थः अतः मित्राह्लादं कर्तुं मित्राय दृश्यति इति विपरीतप्रयत्नः अत्र वर्ण्यते इति मित्रस्य आह्लादं कर्तुम् अर्थात् यः सखा वर्तते तस्य आह्लादं कर्तुं मित्राय दृश्यति इत्यस्य अर्थः कः सूर्यं प्रति द्रोहं करोति एवं सूर्यं प्रति तस्मै दृश्यते अफेन्स् अफेन्स् यस् अर्थात् इदानीम् अत्र शब्दस्वारस्यं केवलं कृद दृह ईर्ष्य असूयार्थानां यं प्रति कोपः इति सूत्रम् किं कृध क्रुध्यति कृद दृह दृश्यति कृद दृह ईर्ष्य असूयार्थानां यं प्रति कोपः इति वर्तते सूत्रम् तत्र यद्यपि द्वितीया भवेत् परन्तु अनेन सूत्रेण तत्र चतुर्थी विभक्तिः आगच्छति अतः मित्राय दृश्यति इति रूपं भवति मित्रं प्रति दृश्यति इति भवेत् मित्रं क्रुध्यति मित्रं दृश्यति मित्रम् उद्दिश्य द्रोहं करोति इति वक्तव्यं दृश्यति इत्यस्य द्रोहं करोति इत्यर्थः क्रुध्यति एवम् अर्थः क्रोधं करोति इत्यर्थः क्रुध्यति इत्यस्य परन्तु अनेन सूत्रेण कृतदृह ईर्ष्य असूयार्थानां यं प्रति कोपः इति कारकविभक्तिप्रकरणे उपलभ्यते इदं सूत्रं तत्र चतुर्थी विभक्तिः आगच्छति इति उक्तम् अतः मित्राय दृश्यति इति रूपं भवति अर्थः कः मित्रं प्रति द्रोहं करोति इत्यर्थः यद्यपि अत्र पश्यतु मित्राह्लादं कर्तुं किं करणीयं मित्रं प्रति स्नेहेन व्यवहारः करणीयः इदानीं पद्मावत्याः अथवा अन्यस्य वा आह्लादं कर्तुं मया किं करणीयं तव यथा आनन्दः भवति तादृशं कर्म मया करणीयं भवति परन्तु यदि विरुद्धकर्म क्रियते तव आह्लादः भवति तदेव विचित्र अलङ्कारः परन्तु अत्र विचित्रकार्यकरणे मित्रस्य आह्लादः कथं भवति इति चेत् अत्र मित्राय दृश्यति इत्यस्य अर्थः मित्राय नाम सूर्याय इत्यर्थः येनं प्रत्येव द्रोहं यदि करोति तर्हि सः कथं वा आह्लादं प्राप्नोति न आह्लादं प्राप्नोति अतः मित्रस्य सख्युः फ्रेंड वर्तते किल तस्य आह्लादं कर्तुं मित्राय द्रोहं करोति सूर्याय दृश्यति इति सूर्यं प्रति सः द्रोहं करोति इत्यस्य अर्थः कः अर्थात् अयं मित्रः इदानीं वदति पश्यतु इदानीं सूर्याय द्रोहं करोति इत्यस्य अर्थं कदा सूर्य
सूर्यं प्रति द्रोहं करोति इत्यर्थः अर्थः सूर्यं प्रति कथं द्रोहं करोति अयम् इति चेत् इदानीं मित्रम् अर्थात् कश्चित् सखा मां प्रति उक्तवान् इदानीमेव मत्साकम् आगच्छतु भवतः आगमनेन मम अत्यन्तं सन्तोषः भवति आह्लादः भवति इति उक्तवान् परन्तु तस्मिन् प्रसङ्गे मम गमनार्थं सन्ध्याकालः आसीत् सन्ध्याकाले मया सन्ध्यावन्दनं करणीयम् आसीत् तदानीं किं वक्तव्यम् इदानीं सन्ध्याकालः अतः त्वया साकम् आगन्तुं नैव शक्यते इति यदि अहं वदामि तदानीं तस्य आह्लादः न भवति तस्य आह्लादं कर्तुं मया किं क्रियते सूर्याय अहं द्रोहं करोमि किमिति सूर्यं प्रति अर्घ्यप्रदानं करणीयमासीत् न कृतवान् एवञ्च सूर्याय अहं द्रोहं कृतवान् अत्र मित्रशब्दः सूर्यं प्रति वदति किल मित्र इति अतः मित्रः मित्रं किं प्राप्नोति आनन्दं प्राप्नोति तेन साकम् अहं गतवान् इत्यर्थः हरे नमः मित्राह्लादं कर्तुं मित्राय दृश्यति प्रतापोऽपि इति वर्तते प्रतापः अपि प्रतापोऽपि प्रकृष्टेन तापम् अनुभूतोऽपि प्रतापः अपि मित्राय दृश्यति इति तथा वक्तुं शक्यते प्रतापोऽपि इति प्रतापः इत्यस्य अर्थः कः प्रतापोऽपि इत्यस्य सामर्थ्यवानपि इत्यर्थः प्रतापः अपि सामर्थ्यवानपि समर्थः सः समर्थोऽपि प्रतापोऽपि समर्थोऽपि इत्यर्थः प्रकृष्टतापः इति भवति प्रतापः इत्यस्य प्रतापोऽपि मित्राय दृश्यति मित्राह्लादं कर्तुम् इति समीचीनं भवति विचित्रालङ्कारः समाप्तः अधिकालङ्कारस्य विवरणं श्वः क्रियते हरये नमः